जनकराजजा मनोहराय मामकामीशताय महितमङ्गलम् कोसलेशाय मन्दहासदासपोषणाय भारतिविनुतसत्यराय मङ्गलम् चारुमेघरूपाय चन्दनादिचर्चिताय हारसकटशोभिताय भूरिमङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलजसदृशदे चारुमङ्गलम् देवकी सुपुत्राय देवदेवोत्तमाय भावजातगुरुवराय भव्यमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्रवदनाय अण्डजावाहनाय अतुलमङ्गलम् विमलरूपाय विदितवेदान्तवेद्याय सुमुखतीर्थकामिताय शुभ्रमङ्गलम् रामदासाय मृदुलहृदयकमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् सीतारामचन्द्राय जनकराजजा मनोहराय मामकाभीष्टदाय महितमङ्गलम् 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 मङ्गलं कर्पूर महनीय गुणात्मने चक्रवर्ति तनोजाय सार्वभौमाय मङ्गलं वेद वेदान्त वेद्याय मेघश्यामलमूर्तये पुंसामोहनरूपाय पुण्यश्लोकाय मङ्गलं मङ्गलाशासनपरे मताचार्य पुरोगमे सर्वैश्च पूर्वै आचार्यै सत्कृतायास्तु मङ्गलम् नीलाचलनिवासाय नित्याय परमात्मने सुभद्रा बलभद्राय जगन्नाथाय मङ्गलम् कल्याणाद्भुतगात्राय कामितार्थप्रदायिनि श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् श्रियकान्ताय कल्याणनिधये निधये दिनम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते श्रीमन्नारायणि नमोऽस्तुते।